ॐ श्रीगणेशाय नमः। श्रीवामनस्तोत्रम्। अदितिरुवाच नमस्ते देवदेवेश सर्वव्यापी जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वेकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवम् यो देव्यस्त्यक्तसङ्घानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितम् यत्पादाब्जलकिन्न सेवारञ्चितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितं यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिता न जानन्ति परमं भावं तं वन्दे सर्वनायकम् हृत्पद्मनिलयो ज्ञानां दूरस्था इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम् यन्मुखाद् ब्राह्मणो जातो बाहुभ्यक्षत्रियो जनी तथैव उरतो वैश्या पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिन्द्राश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्त स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागरा त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान् मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाक्षुक्षालितस्तनी अनुग्राहास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरमेश्वर
त्वाज्ञातं किमस्तीह किं वा मोहयसि प्रभो। तथापि तव वक्ष्यामि यन्मे मनसि वर्तते। वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता। एतन्हन्तुमिच्छामि मत्सुतादिति जायतः। तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा। इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः। उवाच हर्षयन् साध्वीं कृपयाभिपरिलोप्तः। श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव। यतः सपत्नीतनयेष्वपि वात्सल्यशालिनी। त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः। तेषां पुत्रो धनसम्पन्ना हीयन्ते कदाचन। नमस्ते देवदेवेश सर्वव्यापी जनार्दन। सत्त्वादिगुणभेदेन लोकव्यापारकारणे। नमस्ते बहुरूपाय अरूपाय नमो नमः। सर्वेकाद्भुतरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परमज्ञानरूपिणे। सद्भक्तजनवात्सल्य शीलने मङ्गलात्मने। यस्यावताररूपाणि हार्चयन्ति मुनीश्वराः। तमादिपुरुषं देवं नमामीष्टार्थसिद्धये। यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः। तं नमामि जगद्धेतुं मायिनं तममायिनम्। यस्यावलोकनं चित्रं मायोपद्रववारणं। जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवम्। यो देव्यस्त्यक्तसङ्घानां शान्तानां करुणार्णवः। करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितम्। यत्पादाब्जलकिन्न सेवारञ्चितमस्तकाः। अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितम्। यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं। नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु। प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिता। न जानन्ति परमं भावं तं वन्दे सर्वनायकम्। हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः। प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम्। यन्मुखाद् ब्राह्मणो जातो बाहुभ्यक्षत्रियो जनी। तथैव उरतो वैश्या पद्भ्यां शूद्रो अजायत। मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः। मुखादिन्द्राश्चाग्निश्च प्राणाद्वायुरजायत। त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः। त्वमग्निर्निरतिश्चैव
वरुणस्त्वं दिवाकरः देवास्त स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागरा त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान् मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाक्षुक्षालितस्तनीन् अनुग्राहास्मि देवेश हरे सर्वाधिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरमेश्वर त्वाज्ञातं किमस्तीह किं वा मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन् हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिलोक्तः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नीतनयेष्वपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनसम्पन्ना हीयन्ते कदाचन नमस्ते देवदेवेश सर्वव्यापी जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वेकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवम् यो देव्यस्त्यक्तसङ्घानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितम् यत्पादाब्जलकिन्न सेवारञ्चितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितम् यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् ब्रह्माद्या अपि ये देवा
यन्मायापाशयन्त्रिता न जानन्ति परमं भावं तं वन्दे सर्वनायकम् हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम् यन्मुखाद् ब्राह्मणो जातो बाहुभ्यक्षत्रियो जनी तथैव उरतो वैश्या पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिन्द्राश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्त स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागरा त्वमेव जगतामीशो यन्नामस्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान् मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाक्षुक्षालितस्तनी अनुग्राहास्मि देवेश हरे सर्वाधिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरमेश्वर त्वाज्ञातं किमस्तीह किं वा मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन् हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिलोक्तः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नीतनयेष्वपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनसम्पन्ना हीयन्ते कदाचन नमस्ते देवदेवेश सर्वव्यापी जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वेकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनं यस्यावलोकनं चित्रं मायोपद्रववारणं
जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवम्। यो देव्यस्त्यक्तसङ्घानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितम्। यत्पादाब्जलकिन्न सेवारञ्चितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितम्। यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिता न जानन्ति परमं भावं तं वन्दे सर्वनायकम्। हृत्पद्मनिलयो ज्ञानां दूरस्था इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम्। यन्मुखाद् ब्राह्मणो जातो बाहुभ्यक्षत्रियो जनी तथैव उरतो वैश्या पद्भ्यां शूद्रो अजायत। मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिन्द्राश्चाग्निश्च प्राणाद्वायुरजायत। त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वम् अग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः। देवास्त स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागरा। त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान् मे पाहि श्रीहरे। इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाक्षुक्षालितस्तनी। अनुग्राहास्मि देवेश हरे सर्वाधिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम्। अन्तर्यामिन् जगद्रूप सर्वभूतपरमेश्वर त्वाज्ञातं किमस्तीह किं वा मोहयसि प्रभो। तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता। एतन् हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा। इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिलोक्तः। श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्वपि वात्सल्यशालिनी। त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनसम्पन्ना हीयन्ते कदाचन। नमस्ते देवदेवेश सर्वव्यापी जनार्दन सत्त्वादिगुणभेदेन
लोकव्यापारकारणे। नमस्ते बहुरूपाय अरूपाय नमो नमः। सर्वेकाद्भुतरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परमज्ञानरूपिणे। सद्भक्तजनवात्सल्य शीलने मङ्गलात्मने। यस्यावताररूपाणि हार्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये। यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनम्। यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवम्। यो देव्यस्त्यक्तसङ्घानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितम्। यत्पादाब्जलकिन्न सेवारञ्चितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितम्। यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिता न जानन्ति परमं भावं तं वन्दे सर्वनायकम्। हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम्। यन्मुखाद् ब्राह्मणो जातो बाहुभ्यक्षत्रियो जनी तथैव उरतो वैश्या पद्भ्यां शूद्रो अजायत। मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिन्द्राश्चाग्निश्च प्राणाद्वायुरजायत। त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वम् अग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः। देवास्त स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागरा। त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान् मे पाहि श्रीहरे। इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाक्षुक्षालितस्तनी। अनुग्राहास्मि देवेश हरे सर्वाधिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम्। अन्तर्यामिन् जगद्रूप सर्वभूतपरमेश्वर त्वाज्ञातं किमस्तीह किं वा मोहयसि प्रभो। तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता। एतन् हन्तुमिच्छामि
मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा। इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिलोक्तः। श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्वपि वात्सल्यशालिनी। त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनसम्पन्ना हीयन्ते कदाचन। नमस्ते देवदेवेश सर्वव्यापी जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे। नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वेकाद्भुतरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलने मङ्गलात्मने। यस्यावताररूपाणि हार्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये। यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनम्। यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवम्। यो देव्यस्त्यक्तसङ्घानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितम्। यत्पादाब्जलकिन्न सेवारञ्चितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितम्। यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिता न जानन्ति परमं भावं तं वन्दे सर्वनायकम्। हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम्। यन्मुखाद् ब्राह्मणो जातो बाहुभ्यक्षत्रियो जनी तथैव उरतो वैश्या पद्भ्यां शूद्रो अजायत। मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिन्द्राश्चाग्निश्च प्राणाद्वायुरजायत। त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः। देवास्त स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागरा। त्वमेव जगतामीशो
यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान् मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाक्षुक्षालितस्तनीन् अनुग्राहास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरमेश्वर त्वाज्ञातं किमस्तीह किं वा मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन्हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिलोक्तः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्वपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनसम्पन्ना हीयन्ते कदाचन नमस्ते देवदेवेश सर्वव्यापी जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारणे नमस्ते बहुरूपाय अरूपाय नमो नमः सर्वेकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्तजनवात्सल्य शीलने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वराः तमादिपुरुषं देवं नमामीष्टार्थसिद्धये यं न जानन्ति श्रुतयो यं न जानन्ति सूरयः तं नमामि जगद्धेतुं मायिनं तममायिनम् यस्यावलोकनं चित्रं मायोपद्रववारणं जगद्रूपं जगत्पालं तं वन्दे पद्मजाधवम् यो देव्यस्त्यक्तसङ्घानां शान्तानां करुणार्णवः करोति ह्यात्मना सङ्गं तं वन्दे सङ्गवर्जितम् यत्पादाब्जलकिन्न सेवारञ्चितमस्तकाः अवापुः परमां सिद्धिं तं वन्दे सर्ववन्दितम् यज्ञेश्वरं यज्ञभुजं यज्ञकर्मसुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्मप्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् ब्रह्माद्या अपि ये देवा यन्मायापाशयन्त्रिता न जानन्ति परमं भावं तं वन्दे सर्वनायकम् हृत्पद्मनिलयो ज्ञानां दूरस्थ इव भाति यः प्रमाणातीतसद्भावं
तं वन्दे ज्ञानसाक्षिणम् यन्मुखाद् ब्राह्मणो जातो बाहुभ्यक्षत्रियो जनी तथैव उरतो वैश्या पद्भ्यां शूद्रो अजायत मनश्चन्द्रमा जातो जातः सूर्यस्य चक्षुषः मुखादिन्द्राश्चाग्निश्च प्राणाद्वायुरजायत त्वमिन्द्रः पवनः सोमस्त्वमीशानस्त्वमन्तकः त्वमग्निर्निरतिश्चैव वरुणस्त्वं दिवाकरः देवास्त स्थावराश्चैव पिशाचाश्चैव राक्षसाः गिरयः सिद्धगन्धर्वा नद्यो भूमिश्च सागरा त्वमेव जगतामीशो यन्नामास्ति परात्परः त्वद्रूपमखिलं तस्मात् पुत्रान् मे पाहि श्रीहरे इति स्तुत्वा देवधात्री देवं नत्वा पुनः पुनः उवाच प्राञ्जलिर्भूत्वा हर्षाक्षुक्षालितस्तनी अनुग्राहास्मि देवेश हरे सर्वादिकारण अकण्टकश्रियं देहि मत्सुतानां दिवौकसाम् अन्तर्यामिन् जगद्रूप सर्वभूतपरमेश्वर त्वाज्ञातं किमस्तीह किं वा मोहयसि प्रभो तथापि तव वक्ष्यामि यन्मे मनसि वर्तते वृथा पुत्रास्मि देवेश रक्षोभिः परिपीडिता एतन् हन्तुमिच्छामि मत्सुतादिति जायतः तान् हत्वा श्रियं देहि मत्सुतानामुवाच सा इत्युक्तो देवदेवस्तु पुनः प्रीतिमुपागतः उवाच हर्षयन् साध्वीं कृपयाभिपरिलोक्तः श्रीभगवानुवाच प्रीतोऽस्मि देवि भद्रं ते भविष्यामि सुतस्तव यतः सपत्नी तनयेष्वपि वात्सल्यशालिनी त्वया च मे कृतं स्तोत्रं पठन्ति भुवि मानवाः तेषां पुत्रो धनसम्पन्ना हीयन्ते कदाचन।